अश्रेष्ठाय नमः ओम शिष्टदेहां हितां शुभं शुभतीते नमः दक्षध्वंसाय वसत्कर्णाय नमः दक्षाधिकरणपराय नमः कात्यायने सुताय नमः ओम सुमुखाय नमः मारुणां गर्भां गर्भभङ्गां कुशाधं कुलपालपतये नमः ओम श्रेष्ठाय पवमानाय प्रजापतिं दर्शवेषणाय नमः ओम निरेकाराय नमः दीर्घकामाय नमः दिवाकरण वीरनाथप्रियाय नमः वृन्दान बृहस्पतिं विपालकं सुब्रह्मण्याय नमः ओम ब्रह्मरक्षकाय रचिताद्रिभेषाय नमः ओम तिमिरघ्नाय नमः महिराभाय नमः महानीलसमप्रभाय नमः श्रीचन्द्रलिप्ताङ्गाय नमः ओम श्रीपुत्राय नमः श्रीधरप्रियाय नमः लक्षवर्णाय नमः ओम रजनी ध्वंसनभान बिन्दुप्रियाय नमः अम्बिकापुत्राय नमः भयन्धवाय नमः गणनायकनापन्नतारकाय नमः ओम गुप्ताय नमः ओम तप्तवृक्षफलप्रदाय नमः मरुतवृद्धाय नमः महाखर्वाय नमः ओम शितुप्रियाय नमः आयुष्मते नमः ध्यानबुधाय नमः ओम भूताय नमः आयुर्वेदपरायण नमः हंसाय नमः ओम परमहंसाय नमः अवधूतश्रमप्रियाय नमः ओम अश्ववेदाय नमः अश्वहृदयाय नमः ओम हैधैर्यफलप्रदाय नमः सुखाय नमः धर्मक्षाय नमः ओम दुर्मुखाय नमः ओम विशिक्षाय नमः निर्विघ्नाय नमः विघ्नाशकाय नमः आर्याय नमः नाथाय नमः आर्यामाभासाय नमः ओम पद्मनाय नमः ओम फालोचाय नमः लसत्वर्णाय नमः आराधिकाय नमः घनप्रियाय नमः भीष्मसूर्य।